प्राय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वे वाञ्चमे धेनुस्तम आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे यज्ञिः तामग्निवर्णां शान्तिर्गौ शान्ति रजा शान्तिरस्वः शान्तिपुरुषः शान्तिः प्राणानाङ्गरद्धिरसरुद्रामाविशान्तकः सहुरे गृणीमसि विद्मातमुत्संयता बभूथा आभूतु ॐ त्र्यम्बकै ॐ हं ॐ जुं ॐ सः वीर्याचरो गृहे लक्ष्मीराष्ट्रस्य यामुखेतया घोरेभ्यो घोरघोरतरेभ्यः ईश्वर्यै च धीमहि सौः तन्नः शक्तिः प्रचोदयात् नमः।